परिश्रान्तं समरे चिन्तया स्थितं रावणं चक्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैत्यः समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षह्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्थिः एष ब्रह्मश्च विष्णश्च शिवः स्कन्दप्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पुषागवस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टा मार्ताण्डकोंसुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरन्नाशनः। व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनावृष्टिरपामित्रः विन्ध्यवीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमो नमः जयाय जयभद्राय हर्यस्वाय नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्य आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे। नाशयत्येष वैभूतं तदेव सृजति प्रभुः
पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाच्चक्रतवच्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रः देवदेवं जगत्पतिं एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजः नष्टशोको भवत्तथा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अध रविरवदन्निरीक्ष्य रामं मुदितामनाः परमं प्रहृष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगण मध्यगतो वचस्त्वरेति आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते एहि सूर्यसहस्रांशो तेजोरासे जगत्पते अनुकम्पय मां प्रीत्या गृहाणार्घ्यं दिवाकर नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिल्चि नारायण शङ्करात्मने श्रीमित्राय नमः श्रीरवये नमः श्रीसूर्याय नमः श्रीभानवे नमः श्रीखगाय नमः श्रीपूष्णे नमः श्रीहिरण्यगर्भाय नमः श्रीमरीचये नमः श्री आदित्याय नमः श्रीसवित्रे नमः श्री अर्काय नमः श्री भास्कराय नमः तेजसामसि तेजस्वी त्रयीमूर्ति दिवाकरः पद्मबन्धुः सह प्रांशुः आदित्यः शरणं मम ॐ
च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। रविस्तोत्रं जपाकुसुमसंकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसंकाशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। अमिषं मधुपानं च यः करोति रवेद्धिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता। स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्धिने न व्याधिशोक दारिद्र्यं सूर्यलोकं स गच्छति। ब्रह्मोवाच नमस्येयन्मयं सर्वमेतत्सर्वमयश्च यः विश्वमूर्ति परं ज्योतिर्यत्तध्यायन्ति योगिनः। यरुज्मयो यो यजुषां निधानं साम्नां च यो योनिरञ्चिन्त्य शक्तिः। त्रयीमयः स्थूलदयार्धमात्रा परस्वरूपो गुणपारयोग्यः। त्वां सर्वहेतुं परमं च वेद्यमाद्यं परं ज्योतिरवेद्यरूपम्। स्थूलं च देवात्मतया नमस्ते
भास्वन्तमाद्यं परमं परेभ्यः सृष्टिं करोमि यदहं तव शक्तिराध्या तत्प्रेरितो जलमही पवनाग्निरूपां तद्देवतादिविषयां प्रणवाध्यशेषां नात्मेच्छया स्थितिलयावपि तद्वदेव वह्निस्त्वमेव जलशोषणतः पृथिव्याः सृष्टिं करोषि जगतां च तदाध्यपाकम् व्यापी त्वमेव भगवन् गगनस्वरूपम् त्वं पञ्चधा जगदिदं परिपासि विश्वम् यज्ञैर्यजन्ति परमात्मविदो भवन्तम् विष्णुस्वरूपमखिलेष्टिमयं विवस्वन् ध्यायन्ति चापि यतयो नियतात्मचित्ताः सर्वेश्वरं परमात्मविमुक्तिकामा नमस्ते देवरूपाय यज्ञरूपाय ते नमः परब्रह्मस्वरूपाय चिन्त्यमानाय योगिभिः उपसंहर तेजो यत्तेजसः संहतिस्तव सृष्टिर्विधाताय विभो सृष्टौ चाहं समुद्यतः मार्कण्डेय उवाच इत्वेवं संस्तुतो भास्वानब्राह्मण सर्गकर्तृण उपसंहृतवांस्तेजः परं स्वल्पमधारयत् चकार च ततः सृष्टिं जगतः पद्मसंभवः तथा तेषु महाभागः पूर्वकल्पान्तरेषु वै देवासुरादीन् मर्त्याञ्च पस्वादीन् वृक्षवीरुदः ससर्ज पूर्ववद्ब्रह्म नरकाञ्च महामुने इति श्रीमार्कण्डेयपुराणे षष्ठवतितमोऽध्याये आदित्यस्तवम्। नमो मित्रस्य वरुणस्य चक्षसे महो देवाय तद्रुतं सपर्यत दूरे दृशे देवजाताय केतवे दिवस्पुत्राय सूर्याय शंसता सामा सत्योक्तिः परिपातु विश्वतो द्यावा च यत्र ततनन्नः च विश्वमन्यन्निविशते यजेजति विश्वाहापो विश्वाहोदेति सूर्यः न ते अदेवः प्रदिवो निवासते यदेतशेभिः पतरैरथर्यसि प्राचीनमन्यदनुवर्तते रज उदन्येन ज्योतिषायासि सूर्या येन सूर्यज्योतिषा बाधसे तमो जगच्च विश्वमुदयर्षि भानुना तेनास्मद्विश्वमनिरामना आहुतिमपामि वामपदुष्म्यप्यं सुवा विश्वस्य हि प्रेषितो रक्षसि व्रतमहे लयन्नुच्चरसि स्वधां अनो यदद्यत्वा सूर्यो बभ्रवा महे तन्नो देवा अनुमंसीरतकृतं तन्नो द्यावा पृथिवी तन्न आप इन्द्र शृण्वन्तु मरुतो हवं वचः माशूने भूमसूर्यस्य सन्दृशि भद्रं जीवन्तो जरनामशीमहि विश्वाः त्वा सुमनसः सुचक्षसः प्रजावन्तो अनमीवा अनागसः उद्यन्तं त्वामित्रमहो दिवे दिवे ज्योग्जीवाः प्रतिपश्येम सूर्या महिज्योतिर्बिभ्रतं त्वा विचक्षण भास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परिवयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वा भुवनानि केतुना प्रचेरते निच विशन्ते अक्तुभिः अनागास्त्वेन हरिकेश सूर्याह्नाह्नानो वस्य सा वस्य सोदिः
शन्नो भवचक्षसा शन्नो अह्नाशं भानुनाशं हिमाशं घृतेन यथा शमध्वञ्चमसद्दुरो नेतत्सूर्यद्रविनन्धेः चित्रम् अस्माकं देवा उभयाय जन्मने शर्म यच्छतद्विपदे चतुष्पदे अदत्पिबदूर्जयमानमाशितं तदस्मै संयोररपो दधातना यद्वो देवाश्च कृमजिह्वया गुरुमनसो वा प्रयुति देवहेलनम् अरावायो नो अभिदुच्छुनायते तस्मिन् तदेनो वसवो निधेतना। ॐ शान्तिः शान्तिः शान्तिः। दिनकरा शुभकरा दिव्यप्रभाव अनवद्य संचार आदित्य देवा। दिनकरा शुभकरा दिव्यप्रभाव अनवद्य संचार आदित्य देवा। ఉషోదయ కిరణాల శోభిత హేళి వందనంబుల సేతు అందుకో స్వామి। ఉషోదయ కిరణాల శోభిత హేళి వందనంబుల సేతు అందుకో స్వామి। సప్తాశ్వరథమున చరించువాడ సప్తాశ్వరథమున చరించువాడ దీప్తితో లోకాల దీవించు ప్రభువ దీప్తితో లోకాల దీవించు ప్రభువ। దినకరా శుభకరా దివ్య ప్రభావ अनवद्य संचार आदित्य देवा। दिनकरा शुभकर दिव्य प्रभाव अनवद्य संचार आदित्य देवा। ప్రవిమల దృక్కుల భవ్య ప్రకాశ సవినయంబుగ నీదు సంస్తుతి చేతు। ప్రవిమల దృక్కుల భవ్య ప్రకాశ సవినయంబుగ నీదు సంస్తుతి చేతు। ఉదయ ప్రభాకర సదమల హృదయ మధ్యాహ్న మార్తాండ మాణిక్య తేజ। ఉదయ ప్రభాకర సదమల హృదయ మధ్యాహ్న మార్తాండ మాణిక్య తేజ। ఆయంత్ర భానుడ శైత్య కిరణుండ తోయంబులిడుదును హాయిగా నీకు। సాయంత్ర భానుడ శైత్య కిరణుండ తోయంబులిడుదును హాయిగా నీకు। దినకరా శుభకర దివ్య ప్రభావ अनवद्य संचार आदित्य देवा।
दिनकरा शुभकरा दिव्यप्रभावा अनवद्य संचार आदित्यदेवा अनवद्य संचार आदित्यदेवा अनवद्य संचार आदित्यदेवा ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राममगोस्त्यो भगवान् ऋषिः अगस्त्य उवाच राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यमक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चित्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वीरस्य भावनः येषः देवासुरगणान् लोकान् पातिगभस्तिभिः येषः ब्राह्म च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो दनदः कालो यमः सोमो ह्यापाम्पतिः पितरो वसवः साध्या ह्यस्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्विश्वरेता दिवाकरः हरिदस्वः सहस्रार्चितिः सप्त सप्तर्मिरीचिमान् सिमिरोन्मदनः शम्भुस्त्वष्टा मार्ताण्डंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो भेदी ऋग्यजुःसामपारगः घनवृष्टिरपामित्रो विन्द्यवीधिप्लवङ्गमः आतपीमण्डलीमत्र्यः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्म नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः
नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिन्निघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येषश्चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाच्च क्रतवच्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। फलश्रुतिः येन मापत्सु कृच्छ्येषु कान्तारेषु बहेषु च कीर्तयन् पुरुषः कच्चिनावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वां तथागस्त्यो जगाम च यथागतम्। एतत् श्रुत्वा महातेज नष्टशोको भवत्तदा। धारयान्मास सुप्रीतो राघव प्रयातात्मनान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराच्यम्य शुचिर्भूत्वा धनुराधाय वीर्यवान्। रावणं प्रेक्ष्य हृष्ट्वात्मा युद्धाय समुपागमत्। सर्वयत्नेन महतावदे तस्य धृतो भवत्। अधरविरवधन्निरीक्ष्य रामं मुदितमनाः परमं प्रहुष्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। इति श्रीवाल्मीकिरामायणन्तार्गत आदित्यहृदयस्तोत्रम्।